श्रीसूर्यकवचम् घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुलफौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यम् कवचं धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतं पुरुषं द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुं तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखम् शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणाशु प्रकल्पितम् कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि चेत्तुं किं च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रा पद्धतिम् विज्ञायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनाम् य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तु
मशक्यं वर्षकोटिभिः। इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचिताम् श्रीसूर्यकवचम् श्रीसूर्यनारायण परब्रह्मार्पणमस्तु। घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यम् कवचं धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतं पुरुषं द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुं तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि छेत्तुं किं च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्ता समक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रा पद्धतिम् विज्ञायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु
दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनाम् य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः। इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायण परब्रह्मार्पणमस्तु। घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतं पुरुषं द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तां तिरस्कर्तुं तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किं च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रा पद्धतिम् विज्ञायाष्टाक्षरीमेताम्
ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनाम् य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायण परब्रह्मार्पणमस्तु। घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतं पुरुषं द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तां तिरस्कर्तुं तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखम् शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणाशु प्रकल्पितम् कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि चेत्तुं किं च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः
तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रापद्धतिम् विज्ञायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनाम् य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचिताम् श्रीसूर्यकवचम् श्रीसूर्यनारायण परब्रह्मार्पणमस्तु घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यम् कवचं धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतं पुरुषं द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुं तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यम् मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखम् शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणाशु प्रकल्पितम् कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि चेत्तुं किं च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्ता समक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्
तपनः सवितारविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रापद्धतिम् विद्यायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनाम् य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचिताम् श्रीसूर्यकवचम् श्रीसूर्यनारायण परब्रह्मार्पणमस्तु घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यम् कवचं धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतं पुरुषं द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुं तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यम् मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखम् शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणाशु प्रकल्पितम् कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि चेत्तुं किं च तदक्षयम् तस्य हस्ते च सर्वापि
सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्ता समक्षम् हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः तस्य मृत्युभयम् नास्ति सपुत्रो विजयी भवेत् द्वाभ्याम् त्रिभिस्त्रिभिर्वा सन्मन्त्रा पद्धतिम् विद्यायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदम् वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुम् तद्दुर्लभम् खलु दुर्लभम् भक्तिहीनानाम् सुलभम् पुण्यजीविनाम् य इदम् पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलम् वक्तु मशक्यम् वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचिताम् श्रीसूर्यकवचम् श्रीसूर्यनारायण परब्रह्मार्पणमस्तु घृणिर्मे शीर्षकम् पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकाम् च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वाम् पातु विभावसुः वक्त्रम् पातु सहस्रांशुः चिबुकम् पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठम् पातु प्रभाकरः कुक्षिम् दिनमणिः पातु मध्यम् पातु प्रजेश्वरः पात्वंशुमाली नाभिम् मे कटिम् पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुलफौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलम् वपुः इदमादित्यनामाख्यम् कवचम् धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतम् पुरुषम् द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुम् तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यम् चैव दौर्भाग्यम् मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखम् शाश्वतम् सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणाशु प्रकल्पिताम्
कवचम् धारयेद्यस्तु तस्य स्यादखिलम् वशम् सदा गदाधरस्यापि चेत्तुम् किम् च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षम् हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः तस्य मृत्युभयम् नास्ति सपुत्रो विजयी भवेत् द्वाभ्याम् त्रिभिस्त्रिभिर्वा सन्मन्त्रा पद्धतिम् विज्ञायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदम् वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुम् तद्दुर्लभम् खलु दुर्लभम् भक्तिहीनानाम् सुलभम् पुण्यजीविनाम् य इदम् पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलम् वक्तु मशक्यम् वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचिताम् श्रीसूर्यकवचम् श्रीसूर्यनारायण परब्रह्मार्पणमस्तु घृणिर्मे शीर्षकम् पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकाम् च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वाम् पातु विभावसुः वक्त्रम् पातु सहस्रांशुः चिबुकम् पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठम् पातु प्रभाकरः कुक्षिम् दिनमणिः पातु मध्यम् पातु प्रजेश्वरः पात्वंशुमाली नाभिम् मे कटिम् पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलम् वपुः इदमादित्यनामाख्यम् कवचम् धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतम् पुरुषम् द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुम् तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यम् चैव दौर्भाग्यम् मारकस्त्विह दह्यते सूर्येति सुरराजेति
मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखम् शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणाशु प्रकल्पितम् कवचम् धारयेद्यस्तु तस्य स्यादखिलम् वशम् सदा गदाधरस्यापि चेत्तुम् किं च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षम् हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः तस्य मृत्युभयम् नास्ति सपुत्रो विजयी भवेत् द्वाभ्याम् त्रिभिस्त्रिभिर्वा सन्मन्त्रापद्धतिम् विज्ञायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदम् वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुम् तद्दुर्लभम् खलु दुर्लभम् भक्तिहीनानाम् सुलभम् पुण्यजीविनाम् य इदम् पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलम् वक्तुमशक्यम् वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितम् श्रीसूर्यकवचम् श्रीसूर्यनारायण परब्रह्मार्पणमस्तु। घृणिर्मे शीर्षकम् पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकाम् च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वाम् पातु विभावसुः वक्त्रम् पातु सहस्रांशुः चिबुकम् पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठम् पातु प्रभाकरः कुक्षिम् दिनमणिः पातु मध्यम् पातु प्रजेश्वरः पात्वंशुमाली नाभिम् मे कटिम् पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुलफौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलम् वपुः इदमादित्यनामाख्यम् कवचम् धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतम् पुरुषम् द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुम् तदक्षमाम्
विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणाशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि चेत्तुं किं च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रापद्धतिम् विज्ञायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनाम् य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायण परब्रह्मार्पणमस्तु घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमाली नाभिं मे कटिं पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके
त्रयी श्रीसूर्यवर्मणा आवृतम् पुरुषम् दृष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुम् तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यम् चैव दौर्भाग्यम् मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखम् शाश्वतम् सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणाशु प्रकल्पितम् कवचम् धारयेद्यस्तु तस्य स्यादखिलम् वशम् सदा गदाधरस्यापि चेत्तुम् किञ्च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षम् हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः तस्य मृत्युभयम् नास्ति सपुत्रो विजयी भवेत् द्वाभ्याम् त्रिभिस्त्रिभिर्वा सन्मन्त्रा पद्धतिम् विज्ञायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदम् वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुम् तद्दुर्लभम् खलु दुर्लभम् भक्तिहीनानाम् सुलभम् पुण्यजीविनाम् य इदम् पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलम् वक्तुमशक्यम् वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितम् श्रीसूर्यकवचम् श्रीसूर्यनारायण परब्रह्मार्पणमस्तु घृणिर्मे शीर्षकम् पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकाम् च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशो रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वाम् पातु विभावसुः वक्त्रम् पातु सहस्रांशुः चिबुकम् पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठम् पातु प्रभाकरः कुक्षिम् दिनमणिः पातु मध्यम् पातु प्रजेश्वरः पात्वंशुमाली नाभिम् मे कटिम् पात्वमराग्रणीः ऊरो पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्तण्डः पातु पादौ मे पातु मित्रोऽखिलम् वपुः
इदमादित्यनामाख्यम् कवचम् धारयेत् सुधीः स दीर्घायुः सदा भोगी स्थिरा सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतम् पुरुषम् द्रष्टो मशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्ताम् तिरस्कर्तुम् तदक्षमाम् विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यम् चैव दौर्भाग्यम् मारकस्त्विह दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखम् शाश्वतम् सुखमश्नुते सर्वोन्नतगुणाधारम् सूर्येणाशु प्रकल्पितम् कवचम् धारयेद्यस्तु तस्य स्यादखिलम् वशम् सदा गदाधरस्यापि चेत्तुम् किम् च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी सुखस्वपे यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षम् हृदये मुदा सघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्म साक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः तस्य मृत्युभयम् नास्ति स पुत्रो विजयी भवेत् द्वाभ्याम् त्रिभिस्त्रिभिर्वा सन्मन्त्रा पद्धतिम् विज्ञायाष्टाक्षरीमेताम् ओङ्कारादिजपेत्कृति मन्त्रात्मकमिदम् वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुम् तद्दुर्लभम् खलु दुर्लभम् भक्तिहीनानाम् सुलभम् पुण्यजीविनाम् य इदम् पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलम् वक्तु मशक्यम् वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितम् श्रीसूर्यकवचम् श्रीसूर्यनारायण परब्रह्मार्पणमस्तु।